येनाक्षरसमं ईश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वरुणचं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमांसि वयम् आरम्भं कुर्मः। इदानीम् अस्माकं अत्र वयं स्मः दृशिशसी वैयाति इति सूत्रम् अस्माभिः दृष्टं। तदनन्तरं सूत्रम् अस्माभिः इदानीं द्रष्टव्यं। दृढः स्थूलबलयोः इति सूत्रम् अस्माभिः दृष्टव्यम्। दृढः स्थूलबलयोः इति द्विपदं सूत्रम्। तत्र एकक्षणं दृढः स्थूलबलयोः इति अस्ति। द्विपदं सूत्रमस्ति। स्थूलं च बलं च, स्थूलं च बलं च स्थूलबले इति इतरेतर योगद्वन्द्वः। स्थूलबले तयोः इति स्थूलबलयोः इति सप्तमी द्विवचनं। स्थूलबलयोः इति दृढः इति प्रथमा एकवचनं। दृढ शब्दस्य निपातनं करोति। दृढः इति शब्दस्य निपातः अत्र क्रियते। तत्र किमस्ति? दृह इति धातु, अन्यथा द्रिहि इति धातु। दृह द्रिहि वृद्धौ इति अस्ति। तस्मात् धातोः तत्र किं भवति? दृढः इति शब्दः निपात्यते। कस्मिन् अर्थे? स्थूलः इत्यर्थे अथवा बलवान् इत्यर्थे। स्थूलः अथवा बलवान् इत्यर्थे दृढशब्दः निपात्यते। मूलतः तस्य धातुः दृहि इति अथवा दृह इति भवति। तस्मात् दृढ इति शब्दः निपात्यते। दृढ इति शब्दः निपात्यते इति तत्र निपातनमस्ति। तत्र धातुः अस्ति। किं किम् अस्ति तत्र? दृह धातुः भवति अथवा दृहि इति धातुः भवति। तस्मात् अयं शब्दः भवति। पश्यामः एकवारं। दृह धातु, दृह पश्यतु, दृह वृद्धे वृद्धौ इति धातुद्वयमस्ति। दृह वृद्धौ भुवादिगणे अस्ति, अनन्तरं द्रिहि वृद्धौ इति भुवादिगणे अस्ति। तर्हि एताभ्यां द्वाभ्यामपि एतद् रूपं भवति। दर्हति इति भवति। दृह धातु वृद्धौ, टु ग्रो, टु प्रोस्पर् इत्यर्थे दर्हति, दर्हतः, दर्हन्ति, दर्हसि, दर्हतः, दर्हता, दर्हामि, दर्हावः, दर्हामः इति सिद्धरूपं भवति। इति तत्र रूपद्वयम् अस्ति। तत्र पुनः एतद् एकमस्ति। अपरधातुः अस्ति। किमस्ति? एतद् वयं द्रिहि इति धातुं दृष्टवन्तः। द्रहवृद्धौ इति धातुः। तर्हि अपरवृद्ध धातुः अस्ति। एतत् अस्ति दृह। एतदेव दृष्टं वा इदानीं? दृंहति इति रूपं भवति। दृंह भवति। दृहि धातु भवति, परन्तु तत्र दृंह इति भवति प्रयोगे। दृंहति, दृंहतः, दृंहन्ति, दृंहसि, दृंहतः, दृंहता, दृंहामि, दृंहावः, दृंहामः इति सिद्धरूपं भवति। तर्हि एताभ्यां द्वाभ्यां स्थूलः इत्यर्थे अथवा बलवान् इत्यर्थे कः शब्दः निपात्यते? दृढः इति शब्दः निपात्यते। दृढः इति शब्दः निपात्यते। तत्र किं भवति? यदा एतत् सर्वं निपातनमिति वयं जानीमः। कारणं यदा प्रक्रियाः न कृत्वा साक्षादेव आचार्यः एवम् एतस्य शब्दस्य प्रयोगः करणीयः इति आचार्यस्य मतं। तत्र तस्य तु निपातनम् इत्युच्यते। तर्हि तत्र एतत् सर्वं किमपि न भवति। तत्र साक्षात् दृढ इति शब्दः भवति। परन्तु वयम् एकवारं पश्यामः। तत्र
किं निपातनं क्रियते इति तत्र अन्यथा दृहितः इति रूपं भवति। दृहितः इति रूपं भवति। दृहता इति तिष्ठति। दृहता इति स्थिते सति एकवारं एतत् कुत्र प्रक्रिया तु नास्ति एव। प्रक्रिया तु नास्ति एव। केवलं वयं तत् पश्यामः तत्र कथं भवेत् इति तावदेव। यदा दृह इति भवति तदनन्तरं ता भवति। ता भवति चेत् होठः इति सूत्रेण दृक् इत्यस्य स्थाने किं भवति तत्र किं भवति दृ इति अनन्तरं ढ आदेशः भवति। दृढ इति भवति। होठः इति तदनन्तरं ता भवति। तदनन्तरं तत्र एवम् एवम् एतत् सर्वं प्रक्रियाः भवन्ति। दृढ अनन्तरं तस्य चषस्थतोर्धोर्धः इति सूत्रेण थकारस्य थकारादेशः तर्हि दृढधा इति भवति। तदनन्तरं पुनः तत्र किं भवति थकारस्य ष्टुत्वं भवति। थकारस्य ष्टुत्वं भवति चेत् द्र इति भवति। द्र अनन्तरं ठ इति भवति। ष्टुत्वं भवति चेत् एवमेव समानमेव भवति। ढ इति दृढ ढ इति भवति। ठोठे लोपः इति सूत्रेण तस्य लोपः भवति। सर्वं ह्यः अपि वयं दृष्टवन्तः। दृढ इति भवति। दृढ इति तस्मात् सुप्रत्यये रुक्ते विसर्गे दृढः इति रूपं भवति। दृढः इति रूपं भवति। एवं प्रक्रिया भवति तस्य। तर्हि निपातितः शब्दः दृढः इति तत्र इडभावः निपात्यते। तप्रत्यये पर इडभावः इट् इट् भवति चेत् दृहितः इति रूपं भवति। इट् भवति चेत् दृहितः इति एकं रूपं भवति। दृंहितः इति अन्येषु अर्थेषु दृहधातोः अन्येषु अर्थेषु इडागमः भवति। तर्हि दृहितः दृहितो वा दृंहितो अन्यः दृहितो वा दृंहितो अन्यः इति तत्र उक्तमस्ति स्थूलबलयोः। पश्यतु तत्र दृहि वृद्धौ तस्य इडभावः तस्य ढत्वं हस्य लोपः इति तो न लोपश्च एतत् सर्वं तत्र भवति। एतत् सर्वं किं तस्य निपातनविषयः। अस्तु नाम तत्र साक्षात् गच्छामः। प्रभौ परिवृठः इति अग्रिमं सूत्रं। प्रभौ परिवृठः इति अग्रिमं सूत्रं समानमस्ति। तत्र तत्र रूपम् एव भवति। बृह अनन्तरं बृहि वृद्धौ निपातनं प्राग्वत् परिबृहितः परिबृंहितो अन्यः बृठः इति रूपं भवति। बृठः परिवृठः इति रूपं भवति। कस्मिन् अर्थे बृह अथवा बृहि वृद्धौ इति धातोः बलवान् इत्यस्य प्रभौ इति अस्ति। प्रभौ इत्युक्ते कः अर्थः? समर्थौ समर्थे अर्थे समर्थः इत्यर्थे बृहधातोः परिवृठः इति शब्दः निपात्यते। परि उपसर्गपूर्वक बृहधातोः परिवृठः इति निपात्यते। द्विपदं सूत्रमस्ति। प्रभौ परिवृठः। प्रभौ इति सप्तमी एकवचनं, परिवृठः इति प्रथमा एकवचनं। तर्हि सूत्रार्थः किं भवति? पश्यतु परिवृठ इति निपात्यते। प्रभुश्चेद् भवति। प्रभु इति समर्थः इत्यर्थः। समर्थः इत्यर्थे इति समर्थः इत्यर्थे तत्र अयं शब्दः परिवृठः इति शब्दः निपात्यते। तत्र तकार ठत्व थकार ठत्वस्य हलोपस्य च इत्यर्थः। एतत् सर्वं तत्र भवति। एतत् पुनः एतद् वक्तव्यं नास्ति। निपातितं रूपम् इति कृत्वा वयम् अग्रे गच्छामः। परि उपसर्गपूर्वक बृहधातु। बृहधातु एकवारं पश्यामः। बृह इति धातु भवति। बृहधातु बृहधातोः किं रूपं भवति? बृह वृद्धौ इति अस्ति, ब्रह्म वृद्धौ इति अस्ति। तर्हि बृहति बृंहति बर्हति
बर्हति बृंहति इत्यादि रूपाणि भवन्ति तत्र पश्यतु बृहधातु बर्हति इति रूपं भवति वृद्धौ इत्यर्थे पूर्वोक्तसु पूर्वं यदा वयम् उक्तवन्तः तदेव स एव अर्थः अत्रापि बृह इति अनन्तरं पुनः तत्र बर्हति बर्हतः बर्हन्ति इति सिद्धरूपं भवति तर्हि कथं भवति कथं निष्पाद्यते अयं शब्दः साक्षात् परि इति उपसर्गः बृहधातु तदनन्तरं तप्रत्ययः तस्मात् इदम् एवं परिबृहता इत्यस्मात् परिवृठः इति शब्दः निपात्यते परिवृठः इति शब्दः निपात्यते तावदेव वक्तव्यं तस्य तदनन्तरं तत्र इडाभावः यद् सर्वं पूर्वमुक्तं हकारस्य ठकारः इत्यादि इत्यादि यत्किमपि अस्ति तत्सर्वं पूर्वोक्तप्रकारेण यथा पूर्वं भवति भवन्तः तद् द्रष्टुं शक्नुवन्ति यदा केवलं बृ इत्यस्य स्थाने अत्र बकारस्य स्थाने बृह इत्यस्य स्थाने वकारः भवति एतत् सर्वं निपातनस्य वैशिष्ट्यं तत्र एकैकं वक्तव्यं नास्ति बृहता परिबृहता इति अस्मात् शब्दात् इति अलौकिकविग्रहः तस्मात् परिवृठः शब्दः निपात्यते इति तत्र पुनः अन्तः गत्वा किं किम् इति द्रष्टव्यम् अत्र यत्किमपि अस्ति तत्सर्वं निपातनम् कषः इति अग्रिमं सूत्रं कृच्छ्रगहनयोः कषः एतत् सर्वं सप्तमाध्यायस्य सूत्राणि चलति अस्माकं कृदन्तप्रकरणस्य साक्षात् नास्ति कृच्छ्रगहनयोः कषः इति सूत्रम् अत्र किमस्ति तत्र निष्ठाप्रत्ययस्य इडागमनिषेधम् अस्ति अत्र न इट् इति विषयः न नेड्वशिकृति इति अनुवर्तते नेड्वशिकृति इति सूत्रात् नेट् इति अनुवर्तते निष्ठायाम् इति श्वीतितो निष्ठायाम् इति निष्ठायाम् इति अनुवर्तते इट् निषेध सूत्रमस्ति कस्य कस्य कष धातोः कष धातोः किं भवति कषहिंसार्थः कषहिंसार्थधातुः अस्ति कष धातु हिंसार्थे प्रयुज्यते कष इति धातु कषहिंसायां पश्यतु कषहिंसायाम् इति धातुः अस्ति तत्र कषति कषतः कषन्ति इति सिद्धरूपं भवति कषति कषसि कषतः कषथा कषामि कषावः कषामः इति सिद्धरूपं भवति तस्य तत्र किं भवति इति पश्यामः कषति कषधातोः कृच्छ्रगहनयोः इति अस्ति कृच्छ्रश्च गहनं च कृच्छ्रगहने इति इतरेतरयोगद्वन्द्वः कृच्छ्रश्च गहनं च इति कृच्छ्रगहने तयोः कृच्छ्रगहनयोः इति अस्ति कृच्छ्रगहनयोः इति सप्तम्यन्तम् अस्ति कृच्छ्रगहनयोः इति सप्तमी एकवचनम् तदनन्तरं कषः इति षष्ठी एकवचनं कषः इति कषधातोः इति कस्मिन् कस्मिन् अर्थे कृच्छ्र इत्यर्थे पूर्णं कृच्छ्रम् इति गहनम् इत्यर्थे डीप् एतेषु अर्थेषु किं भवति एतेषु अर्थेषु विद्यमानेषु कषधातोः परे यः निष्ठाप्रत्ययः भवति तस्य इडागमः न भवति इति कृच्छ्र गहन इत्येतयोः अर्थयोः कषेः धातोः निष्ठायाम् इडागमः न भवति इति अस्ति अत्र इडागमः न भवति कष्टम् इत्यादि वयं जानीमः न कष्टो मोहः कष्टं शास्त्रम् इत्यादि प्रयोगः भवति तत्सर्वम् एतस्मात् कष धातोः निष्पन्नः शब्दः कृच्छ्र गहन इत्येतयोः अर्थयोः
कषेः धातोः निष्ठायाम् इडागमः न भवति। अत्र सिद्धान्तकौमुदी कषो निष्ठायाम् इट् न स्यात्। एतयोः अर्थयोः इत्युक्ते कृच्छ्र गहनार्थयोः इत्यर्थः। कृच्छ्रार्थे गहनार्थे च वर्तमानात् कष धातोः किं न भवति तप्रत्यये परे अथवा निष्ठायां, केवलं तप्रत्यये परे इति न, तत्त्ववतु निष्ठायां तत्र किं न भवति इट् प्रत्ययः न भवति। आर्धधातुकस्य इड्वलादेः इति इट् प्रत्ययः भवितुमर्हति, तस्य निषेधः क्रियते। एवमेवम् अस्ति। नेड्वशि कृति एतत् सर्वं मया उक्तम् इट् इति भवति। कष्टं दुःखं तत् कारणं च तत्र स्यात् कष्टं कृच्छ्रमाभीलम् इति तत्र अस्ति। तत्र कष्टं दुःखं तत् कारणं च इति उक्तं। कष्टम् इत्युक्ते दुःखम् अथवा तस्य कारणम्, एतद्द्वयमपि कष्टम् इति उच्यते। अमरकोशे अस्ति स्यात् कष्टं कृच्छ्रमाभीलम् इति। कष्टं कृच्छ्रम् एतयोः द्वयोः किमुक्तं तत्र पर्यायशब्दः इति। कष्टं कृच्छ्रम् इति आभीलयोः इति। आभीलं कष्टं कृच्छ्रम् इति आभीलम् इत्युक्ते पर्यायार्थक पर्यायवाची शब्दरूपेण दत्तमस्ति। कष्टम् अनन्तरं कृच्छ्रम्, कृच्छ्रमपि कृच्छ्रेण गतम् इत्युक्ते कष्टेन गतम् इत्यर्थः। कसधातु कषधातु तत्र कषधातोः निष्ठाप्रत्ययः कष कष इति धातु भवति। कषधातोः निष्ठाप्रत्यये कष ता इति भवति। तत्र अर्धधातुकस्य इड्वलादेः इति सूत्रेण तत्र इडागमः भवितुमर्हति, वलादि अर्धधातुक इट्। तर्हि अनेन सूत्रेण तत्र किं करोति, अनेन सूत्रेण इट् निषेधः क्रियते। इट् निषेधः क्रियते चेत् ष्टुनाष्टुः इति सूत्रेण तत्र किं भवति, ष्टुनाष्टुः इति सूत्रेण तत्र ष्टुत्वं भवति। ष्टुत्वं भवति चेत् किं भवति, कष ट इति भवति। कष ट इति भवति, मिलित्वा कष्ट इति भवति प्रातिपदिकं। तस्मात् सुप्रत्यय अमादेशे पूर्वरूपे कष्टम् इति भवति। नपुंसकलिङ्गं कष्टम् इति भवति। पुल्लिङ्गे चेत् कष्टः। यदा प्रथमं तु पुल्लिङ्गे उदाहरणं दत्तमस्ति, कष्टः मोहः। कष्टः मोहः इति अस्ति। तत्र पुल्लिङ्गशब्दः दत्तः, कष्टः मोहः। तत्र किमस्ति, कष्टः मोहः इति मोहः दुःखकारणं भवति इत्यर्थे कष्टः मोहः इति प्रयोगः। यदा कृच्छ्रम् इत्यर्थे, कृच्छ्रम् इत्यर्थे कष्टः मोहः। अपरः अर्थः गहनम् इत्यर्थः अस्ति। गहनम् इत्यर्थे नपुंसकलिङ्गे अस्ति, नपुंसकलिङ्गे अस्ति कष्टं शास्त्रम् इति भवति। गहनम् इत्यर्थे कष्टं शास्त्रम् इत्युक्ते शास्त्रं गहनमस्ति इत्यर्थः, डीप् अस्ति इति। दुरवगाहम् इत्यर्थः, दुरवगाहम् इत्यर्थः। पश्यतु, कष्टं कृच्छ्रमाभीलं कष्टो मोहः कष्टं शास्त्रम् इत्युक्ते दुरवगाहम् इत्यर्थः, दुरवगाहम् इत्यर्थः। यदि अस्मिन् अर्थे नास्ति, कषधातोः कष्टम् अथवा कृच्छ्रम् अथवा गहनम् इत्यर्थः यदि नास्ति, तर्हि किं रूपं भवति, कषितम् इति भवति। तत्र इडागमः भवति, तत्र इडागमः भवति। कष कष इ ता कषितम् इति भवति। तत्र भिन्नं रूपं भवति। एवं साक्षात् क भवति, अनन्तरं ष भवति, अनन्तरं तत्र इडागमनिषेधः नास्ति। तेन कारणेन इडागमः भवति, तदनन्तरं तप्रत्ययः भवति, मिलित्वा कषितम् इति तत्र भवति। कषितम् इति रूपं भवति। एषः अर्थः नास्ति चेत् कषितम् इति रूपं तत्र सामान्यम् इति तत्र समाप्तम् इति। कषितम् अन्यत् इति।
घुषिरविशब्दने इति अग्रिमं सूत्रम्। घुषिरविशब्दने घुषिः अविशब्दने इति द्विपदं सूत्रम्। घुषिः इति प्रथमान्तं शब्दम्। अविशब्दने अविशब्दने अर्थात् किम् अस्ति अविशब्दने इति? अविशब्दने इत्युक्ते शब्दं न करोति, विशब्दनं। विशब्दनं नाम शब्दं करोति इत्यपि। तद् विपरीतम् अभिशब्दनम्। अविशब्दनम् इति शब्दं न करोति इत्यर्थः। तत्र शब्दः नास्ति इत्यर्थे। अविशब्दने अर्थे शब्दं करोति इति अर्थं त्यक्त्वा अन्येषु अर्थेषु तत्र एवं प्रयोगः भवति। तत्र एकक्षणं, तत्र एकम् उदाहरणमस्ति। घुष्टारज्जुः इति उदाहरणमस्ति। घुष्टा इति एकक्षणं, घुष्टा इत्युक्ते घुष्टारज्जुः एकक्षणम् अहं वदामि। कुष्ठम् कुष्ठारज्जुः कुष्ठं पश्यामः। धातुः कः अस्ति? घुषिर अविशब्दने इति धातुः। कः धातुः अस्ति? घुषिर घुषिर अविशब्दने इति अस्ति। घुष धातु घुषिर विशब्दने घुषिर अविशब्दने इति द्वयमस्ति। अत्र घुषिर अविशब्दने अर्थे अस्ति, तत् स्वीकुर्मः वयं। तत्रैव टु मेक् इण्डिस्टिक्ट् सौण्ड् इत्यर्थे घुषिर इति अविशब्दनम् इति। घोषति घोषति घोषतः घोषन्ति घोषसि घोषतः घोषतः घोषामि घोषावः घोषामः इति सुदीर्घमस्ति। यदा विशेष ध्वनिं करोति इति तत्र किमपि अस्ति, टु मेक् इण्डिस्टिङ्क्ट् सौण्ड् इति तत्र अविशब्दनमस्ति। विशब्दनं नाम शब्दं करोति इति। तत्र अविशब्दनमिति किञ्चित् भिन्नम् अर्थः। तत्र चुरादिगणे अपि अत्र वस्तुतः यः धातुः अस्ति तद् भुवादिगणस्य धातुः अस्ति, चुरादिगणस्य धातुः नास्ति इति दर्शयितुं घुषिर् अविशब्दने इति दत्तमस्ति। तर्हि अविशब्दने विद्यमानात् घुषधातोः निष्ठाप्रत्यये परे इट् न भवति। अत्रापि इट् निषेधः अस्ति। तत्र निष्ठाप्रत्यय तप्रत्ययस्य वलादि आर्धधातुक इडापगमः भवितुमर्हति, तस्य निषेधः क्रियते। अहं तद् एकवारं तत्र घुष्टारज्जुः इत्यस्य सेन्स् किमस्ति इति द्रष्टुं प्रयत्नं। पुरातनम् इत्यादिकम् अर्थं स्यात्। घुष्टारज्जुः इत्युक्ते किञ्चित् पुरातनम् इत्यर्थे किमपि स्यात्। अहं वदामि, अनन्तरं पश्यामि। अस्तु, कारणं घुषितम् अन्नम् इत्यादि प्रयोगः अस्ति, तद् वस्तुतः पुरातनम् इत्यर्थे भवति। कथमस्ति? घुष घुषधातु घुषधातोः घुषधातोः कः प्रत्ययः? तप्रत्ययः, रैट्।
घुषधातोः तप् अर्धधातुकस्य इड्वलादेः इति इडागमः भवितुम् अर्हति। अर्धधातुकस्य इड्वलादेः इति इडागमः भवितुम् अर्हति, परन्तु अत्र तस्य निषेधः क्रियते अनेन सूत्रेण। घुषनिष्ठायाम् अनिट् स्यात् इति उक्तम्। तर्हि तत्र किं भवति? घुष्ट इति भवति। घुषत घुषत इति स्थिते तत्र ष्टुनाष्टुः इति सूत्रेण तत्र तकारस्य टकारादेशः, टकारादेशे सति घुष्ट इति भवति, मिलित्वा घुष्ट इति भवति। घुष्ट इति भवति। तस्मात् स्त्रीलिङ्गप्रत्ययः स्त्रीलिङ्ग टापु प्रत्ययः, टापु प्रत्यये रज्जु इति अस्ति खलु, टापु प्रत्ययः, टापु प्रत्यये तत्र प्रक्रियाः भूत्वा किं भवति? घुष्टा इति भवति। तस्मात् सुप्रत्यये तस्य लोपे घुष्टा रज्जुः इति प्रयोगः। घुष्टा रज्जुः इति अस्ति। घुष्टा स्त्रीलिङ्ग, रज्जुः स्त्रीलिङ्ग शब्दः अस्ति इति कृत्वा घुष्टा इति तस्य विशेषणं, घुष्टा रज्जुः इति तत्र विशेषणम् उक्तम् इति तावदेव तत्र वक्तव्यमस्ति। अविशब्दने इति किमर्थम् इति, घुषितं वाक्यं यदा अविशब्दनम् इति यत्र शब्दार्थः भवति, शब्दनम् अर्थः भवति, तत्र तु तत्र यदा पश्यतु घुषितं वाक्यं, घुषितं वाक्यम् इत्युक्ते कः अर्थः? शब्देन प्रकटीकृत अभिप्रायम् इत्यर्थः। पश्यतु तत्र घुषितं वाक्यम्, अन्यत्र यदि शब्दः भवति, शब्दार्थः भवति, तत्र तु किं भवति? घुषितमिति इडागमः भवति। इडागमः तु भवत्येव तत्र तत्र एवमेवं भवति। घुष अनन्तरम् इ अनन्तरं ता इति भवति खलु, एवं मिलित्वा घुषितम् इति रूपं भवति। घुषितम् इति रूपं भवति। तर्हि तस्य आशयः कः? घुषितम् इत्यस्य कः अर्थः? शब्देन प्रकटीकृत अभिप्रायः इत्यर्थः। शब्देन प्रकटीकृत अभिप्रायम् इत्यर्थः घुषितम् इति नपुंसकलिङ्गं। शब्देन प्रकटीकृत अभिप्रायम् इत्यर्थः भवति तस्य। तावदेव तत्र विवरणं कर्तव्यं। घुषिरविशब्दने इति धातु। घुषिः निष्ठायाम् अनिट् स्यात्, घुष्टारज्जुः अविशब्दने किम् इति अभवत्। तदनन्तरम् अग्रिमं सूत्रं, लघु लघु सूत्राणि भवन्ति अत्र। एकैकम् उदाहरणम्। अर्धेः सन्निविभ्यः इति। अर्धेः सन्निविभ्यः समानमस्ति। एकस्मिन्नेव चैन् मध्ये एतानि सूत्राणि चलन्ति। पश्यतु, एतत् सर्वं सप्तमाध्यायस्य द्वितीयपादस्य 19, 20, 21, 20, 3 एवमेवं तत्र रूपाणि भवन्ति। पश्यतु, घुषिरविशब्दने, तदनन्तरं पुनः एतत् अस्ति अर्धेः सन्निविभ्यः इति सूत्रम्। अर्धेः सन्निविभ्यः इति अस्ति। तत्र अर्धेः सन्निविभ्यः इत्यत्र पश्यतु, सं नि अनन्तरं वि इति उपसर्गत्रयम्। संश्च संच निश्च विश्च एतयोः इतरेतरयोगद्वन्द्वः सन्निवयः इति भवति। सन्निवयः बहुवचनं। सन्निवेभ्यः इति तेभ्यः इति सन्निवेभ्यः इति पंचमी, सन्निविभ्यः इति पंचमी बहुवचनं। सन्निविभ्यः तेभ्यः इति सन्निविभ्यः। अर्धेः इति षष्ठी एकवचनम्। अर्धेः अर्ध धातु, अर्धगतौ इति धातु भवति। अर्धगतौ अर्धगतौ याचने च, अर्धगतौ याचने च इति धातु अस्ति। पश्यतु, अर्धगतौ याचने च इति धातु भुवादिगणे अस्ति। भुवादिगणपठितधातुः अस्ति। अर्धति, तत्र पश्यतु, अर्धति, अर्धतः, अर्धन्ति,
अर्धसि अर्धथः अर्धथ अर्धामि अर्धावः अर्धामः याचना इत्यर्थे भवति। याचना अस्मिन् अर्थे गमनार्थक धातुः। याचना अस्मिन् अर्थे अयं धातुः द्विकर्मकः भवति। गतिः अस्मिन् अर्थे तु सकर्मकः एव इति एतस्य धातोः वैशिष्ट्यम्। अर्थद्वयमस्ति धातोः। गत्यर्थः अपि अस्ति, याचनार्थः अपि अस्ति। गत्यर्थे सकर्मकः, याचने अर्थे द्विकर्मकः धातुः एषः। सकर्मकः अपि अस्ति, अकर्मकः अपि अस्ति। एवम् एतस्य धातोः ईषद्विवरणम्। तदनन्तरं पुनः सूत्रार्थं पश्यामः। सम् एतत्पूर्वादार्धेः अर्थात् सम् नि वि इत्येतेभ्यः उपसर्गेभ्यः परं यः अर्धधातुः भवति अथवा सम् नि वि पूर्वक अर्धेः निष्ठायाम् इण् स्यात्। इट् विकल्प इट् निषेधसूत्रम्। इट् निषेधसूत्रमस्ति। इट् निषेधसूत्रं तत्र किं भवति? एतत्पूर्वादर्धेः निष्ठायाम् इट् न स्यात् इति उक्तम्। एतत्पूर्वाद् इत्युक्ते सन्निविभ्यः सम् उपसर्गः, नि उपसर्गः, वि उपसर्गः एतेभ्यः परं यः इट् भवति निष्ठा अर्धधातु, तस्मात् परस्य निष्ठायाः इट् न स्यात् इति। उदाहरणत्रयम्। समर्णः, न्यर्णः, व्यर्णः इति उदाहरणत्रयम्। समर्णः, न्यर्णः, व्यर्णः इति उदाहरणत्रयं भवति तत्र। तत्र पश्यामः वयं समर्णः इति प्रथमम् उदाहरणं पश्यामः। समर्णः सम उपसर्गः। सम उपसर्गपूर्वक अर्धधातु, तस्मात् तत्प्रत्ययः इति स्थितिः। सम उपसर्गपूर्वक अर्धेः सन्निविभ्यः तत्र सम उपसर्गपूर्वक अर्धधातु तत्प्रत्ययः। तत्र अर्धधातुकस्य इड्वलादेः इति सूत्रेण इडागमः भवितुमर्हति। अर्धधातुकस्य इड्वलादेः इडागमः, तस्य अर्धेः सन्निविभ्यः इति अनेन सूत्रेण तस्य इडागमस्य निषेधः। सम अर्धत सम अर्धत इति स्थिते तत्र दकार उत्तर तकारः, तर्हि तस्य नकारादेशः भवति। रदाभ्यां निष्ठातो नो नः समानपदे इति सूत्रेण तत्र किं भवति? तकारस्य नकारादेशः भवति। नकारादेशः भवति। सम अर्ध न इति भवति। सम अर्ध न इति स्थिते तत्र किं भवति? दकारस्य पुनः नकारादेशः भवति। दकारस्य पुनः तदपेक्षया पूर्वस्य विद्यमानस्य दकारस्य धातोः नकारादेशः भवति। तर्हि किं भवति? तत्र धातोः दकारस्य नकारादेशः भवति। धातोः नकारस्य दकारादेशः भवति चेत् सम सम अर न अनन्तरं न आर्न इति भवति खलु। आर्न इति अर्न अनन्तरं न इति भवति। सम अर्न न इति भवति। तर्हि तत्र पुनः रसाभ्यां नोणः समानपदे इति सूत्रेण तत्र किं भवति? नकारस्य नकारादेशः भवति। रसाभ्यतः सम अरन्न रेभात् परस्य नकारस्य नकारादेशः भवति। तर्हि किं भवति? सा म आ र अनन्तरं न, तत्र नकारस्य नकारादेशः भवति। तदनन्तरं न इति भवति।
तदनन्तरम् इदानीं ष्टुनाष्टुः इति भवति। ष्टुनाष्टुः इति सूत्रेण ष्टुत्वं भवति इत्युक्ते नकारस्य पुनः नकारः भवति। तर्हि सा म अर्ण अनन्तरं न इति भवति। मिलित्वा किं भवति? सा मा समर्ण इति भवति खलु। अरे समर्ण इति भवति। एकक्षणं समर्ण इति कथं मुद्रणं करणीयम् इति पश्यामि। न समर्ण इति भवति। न अनन्तरं पुनः नकारः एवं भवति। समर्णः इति भवति। समर्णः इति भवति। तत्र न समर्णः इति न क्षम्यताम् एवमस्ति। इतोपि एकमस्ति खलु। समर्ण इति सम अर्ण अर्ण न इति भवति। न इति भवति। झरोझरि सवर्णे इति सूत्रेण तत्र एकस्य नकारस्य लोपः भवति। झरोझरि सवर्णे इति विकल्प रूपद्वयमस्ति, वैकल्पिकमस्ति। अर्थात् तत्र एकस्य नकारस्य लोपः भवति। झरोझरि सवर्णे इति सूत्रेण विकल्पेन एकस्य नकारस्य लोपः भवति। इति विकल्पेन लोपे किं भवति? तत्र समर्ण इति एकनकारात्मकरूपं भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे समर्णः। तदेव तत्र सिद्धान्तकौमुद्याम् उदाहरणे समर्णः इति एकनकारात्मकं रूपं दत्तमस्ति। तत्र पश्यतु। तत्र समर्णः इति एकनकारात्मकः एवं भवति। झरोझरि सवर्णे इति सूत्रेण नकारस्य लोपः भवति। यदि लोपः नास्ति तर्हि तत्र एवं भवति। तत्र अहं पूर्वं यथा दर्शितवान् तथा भवति। पूर्वोक्तप्रकारेण तत्र किं किं भवति? तत्र सम समर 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 न अनन्तरं न एवं भवति। समर्णः इति रूपद्वयमस्ति। समर्णः इति एकनकारात्मकरूपमपि अस्ति, समर्णः इति द्विनकारात्मकरूपमपि अस्ति। झरोझरि सवर्णे इति सूत्रस्य आधारेण तत्र लोपः इति एकं रूपम्। तदनन्तरं तत् अग्रिमम् उदाहरणमस्ति नि उपसर्गपूर्वक अर्धधातु। तस्मात् न्यर्णः इति रूपं भवति। नि पूर्वक अर्धधातु। नि पूर्वक अर्धधातु अस्ति। तस्मात् तप्रत्ययः इति अलौकिकविग्रहः। अलौकिकविग्रहः यदा पूर्वं तत्र सर्वं भवति। नि अर्ध इति स्थिते अर्धेः सन्निविभ्यः इति इट् निषेधः भवति। अनन्तरं दकारस्य नकारः, तदनन्तरम् उभयत्रापि नकारः भवति चेत् तत्र किं भवति? किं भवति? नि इति नि इति अस्ति। नि इति एकमस्ति। अनन्तरं पुनः किम् अस्ति? अर्धे तत्र नि तत्र अर्ण इति भवति। अर्ध नि अर्ध पुनः न नि अर्ध न इति भवति। तदनन्तरं तत्र पुनः दकारस्य नकारादेशः नि अनन्तरं अरन् अर्ध इति भवति। आ र
न न इति भवति। क्षम्यतां, किञ्चित् मुद्रणे समस्या भवति। एवं भवति, अत्र एकं एतदपि आवश्यकं खलु। यस्, एवम्। इदानीं रसाभ्यां नोणसमानपदे इति सूत्रेण तत्र किं भवति, तत्र नकारस्य नकारादेशः नि नि आ र न अनन्तरं न इति भवति। तदा पुनः तत्र एवं यदा पूर्वं तत्र यदा सर्वं भवति, किं भवति, नकारस्य एकस्य नकारस्य लोपः भवति झरोझरिसवर्णे इति नि प्लस् आ, तत्र यणादेशः भवति। नि प्लस् आ, तत्र यणादेशः भवति चेत् न्य इति भवति। नि प्लस् आ न्य, र एकस्य नकारस्य लोपः, तर्हि तत्र पुनः तत्र किम् अवशिष्येत, एकस्य नकारस्य लोपे तत्र पुनः न्यर्णः इति अवशिष्यते। सुप्रत्ययरुक्ते विसर्गे न्यर्णः इति रूपं भवति। यदि तत्र किं नास्ति चेत्, यदि नकारस्य द्वित्वम् अस्ति, तस्य लोपः यदि न भवति चेत् न्या र न अनन्तरं न इति भवति, न्यर्णः इति भवति। न्यर्णः इति एवं रूपाणि भवन्ति। तर्हि एवं रूपद्वयं तस्यापि भवति। न्यर्णः इति एकनकारात्मकं रूपं भवति, न्यर्णः इति द्विनकारात्मकं रूपं भवति इति द्विधा भवति। समाप्तं। तदनन्तरम् अग्रिममस्ति व्यर्णः, समानमेव भवति। वि इति, तत्र वि इति करोति चेत् अभवत् तत् कार्यं। वि इति भवति चेत् वि अर्धन, वि अर्धन व्या इति भवति, व्यर्णः भवति। एवं रूपं भवति तस्य, व्यर्णः इति रूपम् इति। तत् समानमस्ति, तत्र किमपि वक्तव्यं तथा नास्ति। नि उपसर्गपूर्वक इव वि उपसर्गः भवति चेत् व्यर्णः इति रूपं भवति। तर्हि एवं वि पूर्वक अर्धधातोः व्यर्णः इति रूपं भवति। अग्रिमम् इदानीं तावदेव अस्ति। अनन्तरम् एतस्मात् भिन्नम् आगच्छति, यदि उपसर्गः नास्ति तर्हि तत्र किं भवति, अर्धितः इति रूपं भवति, इडागमः भवति। अर्धितो अन्यः, अर्धधातु तप्रत्ययः इडागमः अर्धितः इति रूपं भवति। तदन्तिमं भवति। तत्र उपसर्गः यदि नास्ति, केवलम् अर्धधातुः अस्ति चेत् इडागमः भवति, एवं रूपं भवति, अर्धित इति भवति, अर्धित इति रूपं भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे अर्धितः इति रूपं भवति। इति तत्सूत्रं समाप्तं। समानमेव अग्रे गच्छति, समानक्रमे अग्रिमं सूत्रं, तत्र किमस्ति अग्रिमं सूत्रम्, अभेश्च अविदूर्ये इति। अभेश्चाविदूर्ये इति सूत्रम्। अभेः च अविदूर्ये इति त्रिपदं सूत्रम्। अविदूरस्य भावः आवि अस्ति, आविदूर्यम् इति। अभेः च आविदूर्ये इति अस्ति, अभेः च आविदूर्ये इति अस्ति। अविदूरस्य भावः आविदूर्यम्। अविदूरम् इत्युक्ते न अतिदूरम् इत्यर्थः। विदूरं नाम दूरे इत्यर्थः। न अविदूरं नाविदूरम्, आविदूरम् इति।
इत्युक्ते न अतिदूरं न आसन्नं वा इत्यर्थे अभि उपसर्गपूर्वक अर्धधातोः निष्ठाप्रत्यये परे इडागमः न भवति। आविदूर्ये अर्थे गम्यमाने अर्थात् किं न अतिदूरं न आसन्नं वा बहु दूर नहीं अधिक समीपमपि नास्ति इत्यर्थे अभ्यर्णम् इति प्रयोगः। तत्र अभि इति उपसर्गः अभि इति उपसर्गपूर्वक किं भवति अर्धधातु तत्र अनुवृत्तिः अस्ति अर्धेः इति पूर्वसूत्रात् अर्धेः इति अनुवर्तते नेड् वशिकृति इति सूत्रात् नेड् इति अनुवर्तते निष्ठायाम् इति अर्थिषु इति तु निष्ठायाम् इति निष्ठायाम् इति तर्हि अभि शब्दादुत्तरस्य अर्धेः आविदूर्ये अर्थे निष्ठायाम् इडागमः न भवति। इडागम निषेधः क्रियते। इडागम निषेधः अस्ति। किं किमस्ति अभिशब्दात्तरस्य आविदूर्ये अर्थे अर्धेः अभिशब्दादुत्तरस्य अर्धेः आविदूर्ये अर्थे निष्ठायाम् इडागमः न भवति इति उक्तम्। इडागमस्य निषेधः क्रियते। इडागम निषेधः अत्र क्रियते। तत्र एवमस्ति यदा पूर्वमेव वयं कृतवन्तः तद्वदेव भवति। अत्रापि विशेषः कोऽपि नास्ति। अभि इति उपसर्गः भवति अर्धधातु विदूरार्थः नास्ति। अर्थः स्पष्टं कस्मिन् अर्थे अर्धेः अविदूर्ये अर्थे। अविदूर्यस्य अर्थः उक्तः न अतिदूरं न आसन्नम् इति। सिद्धान्तकौमुद्यां किमपि विशेषतया दत्तं नास्ति। अभेश्च अविदूर्ये अविदूरस्य भावः अविदूर्यं तस्मिन् गम्ये अभेः परः अर्धिः अनिट्कः इत्यर्थः। सामीप्ये इत्येव तु न उक्तम्। अनतिदूरस्य असंग्रह आपत्तेः इति न अतिदूरम् इति तत्र दत्तमस्ति। न अतिदूरं न आसन्नं वा इति तत्र प्रयोगे स्पष्टमुक्तं सिद्धान्तकौमुदीकारेण। तत्र पश्यतु न अतिदूरं न अतिदूरम् आसन्नं वा इत्युक्ते न अतिदूरमपि नास्ति अनन्तरम् असमीपमपि नास्ति इत्यर्थे अभ्यर्णम् इति प्रयोगः। तत्रापि प्रक्रियादृष्ट्या किमपि द्रष्टव्यं नास्ति। तत्रापि एवम् अभि उपसर्गपूर्वक अर्धधातु अभि उपसर्गपूर्वक अर्धधातोः एवं रूपं भवति। समानमस्ति। वि अभि अर्ध न अभि अर्न न अनन्तरं किं भवति अभ्यर्ण। अभ्यर्णः इति रूपं भवति। अभ्यर्णः इति एकनकारात्मकरूपं भवति। यदि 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 तत्र नकारस्य लोपः नास्ति चेत् द्विनकारात्मकः अभ्यर्णः इति रूपं भवति। अत्र अभ्यर्णः इति पुल्लिङ्गे उक्तवान्। वस्तुतः अत्र नपुंसकलिङ्गं रूपं दत्तमस्ति। तेन कारणेन नपुंसकलिङ्गं पश्यामः। तत्र अभ्यर्थितमन्यत् अभ्यर्थितमन्यत् अभि इति अस्ति। तत्र अभि अर्ध इत अभ्यर्थित एवं भवति अन्यत्। यदि तत्र अयम् अर्थः नास्ति कस्मिन् अर्थे नास्ति चेत् आविदूर्ये इति अर्थः नास्ति चेत् तत्र अभ्यर्थितः इति रूपं भवति। अभ्यर्थितः इति रूपं भवति। अग्रिमं सूत्रं क्रमः अनुवर्तते। नेरध्ययने वृत्तम् नेरध्ययने वृत्तम् इति अस्ति। न इट् निष्ठायाम् इति अनुवर्तते। ण्यन्तात् वृतेः वृत्तधातु व्रतुवर्तने इति धातु। व्रतुवर्तने इति धातोः निजन्तम् इत्युक्ते वृत्ति।
वृत्ति नेहे इति न इट् वृत्ति इति ण्यन्तवृतधातोः क्त प्रत्यये परे इट आगमः न भवति। अनन्तरं तत्र किं भवति धातोः नि प्रत्ययस्य लुक् लोपः भवति। एतद्वयोः अपि निपातनं कृत्वा वृत्त इति शब्दस्य निपातनं तत्र किमस्ति कस्मिन् अर्थे अध्ययने इत्यर्थे अधीयमाने अर्थे अधीयमाने अर्थे इत्युक्ते अध्ययने अर्थे यदि अध्ययन करता है अध्ययन करोति अध्ययनं करोति इत्यर्थे ण्यन्त धातु तस्मात् तप्रत्ययः तस्य इडागमस्य निषेधः अथवा अभावः धातोः नि तस्य लोपः लुक् लोपः एतद्द्वयं तत्र निपात्यते। तदेव पश्यतु ण्यन्तस्य वृत्तेः निष्ठायाम् अध्ययनार्थे वृत्तम् इति इडभावः निलुक् च निपात्यते इति काशिका। ण्यन्तस्य वृत्तेः वृत्त ण्यन्त निष्ठायां निष्ठा प्रत्यये परे अध्ययने अर्थे गम्यमाने वृत्तम् इति इडभावः निलुक् च निपात्यते। मनोरमा सिद्धान्तकौमुद्यामपि एवमेव ण्यन्तात् वृत्तेः तस्य इडभावः निलुक् च अधीयमाने अर्थे। वृत्तं छन्दः छात्रेण सम्पादितम् अधीतम् इति यावत्। वृत्तं छन्दः इत्युक्ते छन्दः छात्रेण छन्दः वृत्तम् अधीतम् इत्यर्थः। तस्मिन् अर्थे वृत्तम् इति शब्दस्य प्रयोगः। कः धातुः व्रतुवर्तने इति धातुः। व्रतुवर्तने इति धातुः। भुवादिगणे अस्ति वयं जानीमः वर्तते वर्तेते वर्तते वर्तसे वर्तेते वर्तद्वे वर्ते वर्तावहे वर्तामहे इति सिद्धरूपं तत्र वृतुवर्तने इति धातु। तत्र वृतुधातोः तत्र किं भवति नेरध्ययने वृत्तम् इति सूत्रेण किं किं भवति नेः लुक् इड अभावः व्रतु वर्तने इति धातु तस्मात् इड व्रत धातु अस्ति खलु व्रत इति धातु इट् धातु अस्ति इट् इडागमः अस्ति तर्हि इ अपि अस्ति निच् अस्ति खलु व्रत निच् अहं निच् स्थापयित्वा एव वृति इति निच् सहितमस्ति वृति इति निच् सहितं तर्हि अत्र विषयद्वयं भवति निपातितं भवति विषयद्वयं निपात्यते किं किं निपात्यते एकं तु इडभावः इडभावः इति इडभावः इति तत्र एकः विषयः। अपरः विषयः किमस्ति नेर्लुक् नेः लुक् इति विषयद्वयम् अत्र निपात्यते अनेन सूत्रेण। वृत्ति आर्धधातुकस्य इड्वलादेः इति इडागमः भवितुमर्हति तस्य निषेधः अनेन सूत्रेण निपात्यते नेः लुक् अपि निपात्यते। तर्हि किं भवति नेः निप्रत्ययस्य लोपः इडागमः अपि नास्ति तर्हि वृत्त इति भवति। तस्मात् सुप्रत्ययस्य अमादेशे पूर्वरूपे किं भवति वृत्तम् इति भवति। वृत्तम् अमादेशे पूर्वरूपे वृत्तम् इति भवति। वृत्तं छन्दः इति अस्ति। वृत्तं छन्दः
वृत्तं छन्दः इति तस्य एवं प्रयोगः। वृत्तं छन्दः इति प्रयोगः। तत्र वृत्तं छन्दः इत्युक्ते छात्रेण सम्पादितम् अधीतम् इति यावत्। अन्यत्र तु वर्तिता रज्जुः, रज्जुः इति विशेषणम्। अन्यत्र तु किमपि नास्ति। अन्यत्र तु किं भवति, वृत्ति भवति, अनन्तरम् इडागमः भवति, तप्रत्ययः भवति। तत्सर्वं पुनः यदा यथा पूर्वं तत्र नियमाः भवन्ति। तत्र वर्तिता इति वर्त ईता, व्रत वर्त भवति गुणः, अपगतलघुपदस्य इति गुणः भवति। तत्र एवं भवति खलु, व्र इति भवति, व्रत इति भवति, तदनन्तरं ता भवति, तप्रत्ययः, अनन्तरं तत्र ता भवति चेत् तस्य पुनः इड आगमः भवति, अनन्तरं पुगन्तलघुपदस्य इति गुणः भवति चेत् वर्ति त इति भवति। तदनन्तरं स्त्रीलिङ्गे टापु प्रत्यये तत्र वर्तिता इति भवति। टापु प्रत्यये वर्तिता इति रूपं भवति। वर्तिता रज्जुः इति तत्र उदाहरणं। रज्जुः इति स्त्रीलिङ्गमस्ति इति कृत्वा तत्र स्त्रीलिङ्गप्रयोगः वर्तिता रज्जुः इति। श्रुतं पाके इति अग्रिमं सूत्रम्। श्रुतं पाके लघुलघुसूत्राणि, तेन कारणेन वयम् अग्रे गन्तुं शक्नुमः। तत्र पश्यतु, नेरध्ययने इदानीं समाप्तं। श्रुतं पाके इति अस्ति। श्रादि श्रपयत्योः ते श्रुभावः निपात्यते। क्षीरहविषोः पाके। कः धातुः? श्रापाके इति धातुः। श्राति श्रपयत्योः इति उक्तम्। श्राति श्रपयत्योः केवलं श्रा धातु, अनन्तरं ण्यन्त श्रा धातु, एतयोः द्वयोः, तदेव श्राति श्रपयति इत्युक्ते श्रा धातु साक्षात्, श्रा धातु निजन्त श्रा धातोः तप्रत्यये परे धातोः स्थाने, श्रा धातोः स्थाने श्रु इति तत्र आदेशः निपात्यते। कस्मिन् अर्थे? यदि क्षीरः हविष् एतयोः द्वयोः पाकार्थे, क्षीरस्य क्षीरपाकः अथवा किं भवति, हविः, यदि एतयोः पाकः भवति चेत् श्रा इत्यस्य स्थाने श्रु इति निपात्यते। तेन किं भवति? श्रुतं क्षीरं स्वयमेव विक्लिन्नं पक्वं वा इत्यर्थः। अर्थात् अपने आप उबला हुआ दूध इति स्वयमेव पक्वं हविः इत्यादि अर्थे श्रुतं क्षीरं, श्रुतं क्षीरम् इति स्वयमेव विक्लिन्नं पक्वं वा इत्यर्थः। एवं तत्र एवं प्रयोगः, श्रुतं क्षीरमिति। तत्र श्रा इति धातुः अस्ति। श्रापाके इति धातुः अस्ति। भुवादिगणे श्रा धातु, तत्र श्राति इति रूपं भवति। श्राति, श्रातः, श्रान्ति इति एकं रूपम्। अपरं रूपं श्रापयति इति निचन्तम्। एकमेव द्रष्टव्यं, समानमस्ति, निपातनं क्रियते खलु। तर्हि श्रा इति धातुः भवति, तस्मात् तप्रत्ययः भवति, इडागमनिषेधः, इडागमः निषेधः भवति। तदनन्तरं तत्र किं किं भवति, तत्र एतदस्ति, वस्तुतः श्रपि इति भवितुमर्हति। इदानीं पश्यतु, अत्र श्रा इत्यस्य स्थाने श्र इति आदेशः, श्र इति आदेशः श्रुत इति भवति। श्रुतम् इति मिलित्वा किं भवति, श्रुतम् इति भवति। नपुंसकलिङ्गे श्रुतं किं भवति, श्रुतं क्षीरम् इति भवति। क्षीरार्थे अस्ति, क्षीरपाकः इत्यर्थः। अन्यत्र तु किं भवति, क्षीरहविर्भ्याम् अन्यत्तु श्राणम् इति रूपं भवति। श्राणम्
श्राणमिति रूपं भवति। तत्र श्रा भवति, श्रा भवति चेत् अन्यत्र तु श्राणमिति भवति, श्रात्ता भवति, तत्र पुनः नकारादेशः भवति, तदा श्राणम् इति रूपं भवति इति तावदेव वक्तव्यमस्ति। एतेन सह वयम् अत्र तिष्ठामः। किं सूत्रं दृष्टं? श्रुतं पाके इति एतावत्पर्यन्तम् अभवत्। वादान्तशान्तपूर्णदस्तपष्टच्छन्नज्ञप्ताः इति सूत्रं वयं श्वः पश्यामः। स एव विषयः निपातनम् इत्यादिकम् अनुवर्तते, तत्र समानमेव अनुवृत्तिः भवति, तत्र एतदेव सूत्रं श्वः पश्यामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। मिलामः श्वः। धन्यवाद महोदय।